नमस्काराः मित्राणि। कौमुद्याः वादिप्रकरणे विगते पाठे यः स्थादिष्वभ्यासेन चाभ्यासस्य इति सूत्रं व्याख्यातुम् आरब्धम् आसीत्। साधारणतया तस्य सूत्रस्य अर्थः बोधितः आसीत्, परन्तु मन्ये पूर्णतया सुस्पष्टरूपेण अवगतो भवेन् न वा भवद्भिः। अतः सूत्रमिदं पुनरपि सुस्पष्टतया विस्तरशः व्याख्यातुम् आरभ्यते। उक्तमासीत् यत् सूत्रेऽस्मिन् वाक्यद्वयं वर्तते। चत्वारि पदानि अत्र सन्ति। पूर्वसूत्रात् प्राक्सितात् इति पदे अडव्यवाये इति पदात् एकदेशानुमत्या व्यवाये इति पदम् अपि इति पदं च अनुवर्तते। उपसर्गात् सुनोति इति सूत्रात् उपसर्गात् इति अनुवृत्तम् अस्त्येव। सहे साडः सः इति सूत्रात् सः इति अनुवृत्तम् अपदान्तस्य मूर्धन्यः इति अधिकारो वर्तते एव। अतः सूत्रस्य यत् प्रथमं वाक्यं सितात् प्राक् स्थादिषु अभ्यासेन व्यवाये अपि उपसर्गस्थात् निमित्तात् परस्य सस्य अभ्यास व्यवधाने अपि षत्वं भवति इति एकं वाक्यं। द्वितीयं येषाम् एव स्थादीनाम् अभ्यासस्य च षत्वं भवति इति द्वितीयं वाक्यं। तत्र प्रथमं वाक्यं विधिवाक्यं, द्वितीयं वाक्यं नियमवाक्यं। विधिरत्यन्तम् अप्राप्तौ सिद्धे सति आरंभो नियमार्थः। यत्र अत्यन्तम् अप्राप्तिः तत्र विधानं विधिः। यत्र तु विध्यन्तरेणैव सूत्रान्तरेणैव तत् कार्यं सिद्धम् अस्ति पूर्वतः एव, तत्र यद् विधानं तत् नियमार्थं भवति। प्रथमं विधिवाक्यं विचारणीयम्। विधिवाक्यं किमस्ति? सितात् प्राक् स्थादयः ये धातवः ते कति सन्ति? 10। तेषां सकारस्य उपसर्गस्थात् निमित्तात् अभ्यासेन व्यवायेपि षत्वं भवति। अस्य प्रथमम् उदाहरणं विचारणीयम्। सूत्रे अस्य उदाहरणं किं दत्तम् अस्ति? निशिषेधा, निशिषिधतुः, निशिषिधुः। सिद्धधातोः प्रकरणम् अस्ति सिद्धगत्यां। तस्य लिटि रूपं भवति शिषेध, शिशिधतुः, शिशिधुः, शिषेधिथ, शिशिधतुः, शिशिध, शिषेध, शिशिधिव, शिशिधिम। एषु रूपेषु अभि, नि, वि इत्यादि उपसर्गाणां योगे नि इति उपसर्गयोगे कृते नि शिषेध इत्यत्र
नि इति उपसर्गः वर्तते, तत्र षत्वनिमित्तं वर्तते इण इकारः, तस्मात् परः अभ्यासः वर्तते सि इति, तस्मात् परः उत्तरखण्डे सिद्ध धातोः सकारः अस्ति, तस्य सकारस्य स्थाने अपि किंच अभ्यासस्य सि इत्यत्र सकारस्यापि उभयोः अपि दन्त्ययोः सकारयोः स्थाने अनेन सूत्रेण षत्वं भवति, मूर्धन्यादेशो भवति। निशेषेध इति रूपं जायते, एवं द्विवचने निशेषिधतुः, बहुवचने निशेषितुः। प्राक् उभावपि सकारौ दन्त्यौ सत्त्वविध्यनन्तरम् उभौ अपि मूर्धन्यौ षकारौ संजातौ। अत्र भवद्भिः प्रश्नः कर्तुं शक्यते। कः प्रश्नः? यत् निषेध इति प्रयोगस्तु अनेन सूत्रेण विनापि सिद्धः भवति। कथं भवति? सिषेध इत्यत्र अभ्यासे यः इण् इकारः, तस्मात् परो यः धातोः सकारः, तस्य षत्वं तु उपसर्गयोगं विनापि भवत्येव। आदेश प्रत्यययोः इति सूत्रेण भवति। इणः परः आदेशरूपः सकारः अस्ति, तस्य आदेश प्रत्ययोः इति षत्वं भवति। अयश्च अभ्यासस्थः सकारः, तस्यापि षत्वम् उपसर्गात् सुनोति इति सूत्रेण सिद्धम्। उपसर्गः नि, तत्र निमित्तम् इण् इकारः, तस्मात् परः सिद्ध धातोः अवयवः सकारः, अभ्यासस्थः, तस्यापि षत्वं सिद्धमेव। तर्हि अनेन सूत्रेण किं क्रियते? का आवश्यकता अस्य सूत्रस्य इति प्रश्नः अस्ति। अस्य सूत्रस्य यत् उदाहरणं दत्तमस्ति अत्र निषेधा, तत्र तु एतेन सूत्रेण विनैव उभयोरपि सकारयोः स्थाने षत्वं सिद्धमेव अस्ति। उत्तरखण्डस्य सकारस्य षत्वम् आदेश प्रत्यययोः इत्यनेन, अभ्यासस्य सकारस्य षत्वम् उपसर्गात् सुनोति इत्यनेन सिद्धमेव अस्ति। किम् अनेन सूत्रेण? अस्य सूत्रस्य किं प्रयोजनम्? अयं प्रश्नः अस्ति न वा? अस्ति। तर्हि अस्य प्रश्नस्य उत्तरं वक्तव्यम्। अस्य विधिवाक्यस्य प्रयोजनं किमस्ति इति वक्तव्यम्। त्रीणि प्रयोजनानि सन्ति। इदं यत् प्रथमं विधिवाक्यं, तस्य प्रयोजनानि त्रीणि सन्ति। प्रथमं, यत्र सकारः आदेशरूपो नास्ति, तत्र अभ्यासात् परस्य सकारस्य आदेश प्रत्यययोः इत्यनेन षत्वं भवितुं नार्हति। यथा सेनी इति नाम धातुः वर्तते, उपसर्गात् सुनोति इति सूत्रे सेनय इति ग्रहणं वर्तते। तस्मात् धातोः लिटि तु उदाहरणं भवितुं नार्हति। यतोहि लिटि लकारे सेनि इति अनेकाचः धातोः लिटि परे आम् प्रत्ययो भवति। तास्य अनेकाच आम् वक्तव्यः। आमि प्रत्यये आमः परस्य लिटः लुकि, क्रीलिट् भूलिट् अस्लिट् एतेषाम् अनुप्रयोगे सेनयां चकार, सेनयां बभूव, सेनयामास इति रूपाणि भवन्ति। तत्र तु सेनि धातोः अभ्यासः नास्ति। अस्य उदाहरणं भवितुम् अर्हति सेनि धातोः इच्छायाम् अर्थे सनि प्रत्यये
सेनयितुम् इच्छति शिशेनयिषति। तत्र अभि इत्यादि उपसर्ग योगे अभिशिषेणयिषति इत्यादयः प्रयोगाः। सेनि इति धातोः इच्छायां सनि सनः इडागमे संयंगो इति धातोः प्रथमस्य एकाचः द्वित्वे कृते अभ्यास कार्ये कृते से सी सेनि इस धातोः इकारस्य सार्वधातुकार धातुकयोः इति गुणे अयादेशे सिसे नै स इति रूपं भवति सनः सकारस्य आदेश प्रत्यययोः इति षत्वे सिसे नै श इति धातु रूपं जायते। सन्नन्तत्वात् धातु संज्ञा भवति लटि सिसे नैषति इति भवति। अभि इत्यादि उपसर्ग योगे अभिशिसे नैषति। अत्र अभ्यासात् परस्य सकारस्य षत्वं किम् आदेश प्रत्यययोः इत्यनेन भवितुम् अर्हति? नार्हति। कुतः? तत्र यः सकारः स आदेश रूपो नास्ति। आदेश प्रत्यययोः इत्यनेन तु आदेशस्य सस्य प्रत्ययावयवस्य च सस्य मूर्धन्यादेशो भवति। अतः एतादृशे स्थले अभ्यासात् परस्य सस्य षत्वविधानार्थम् इदं सूत्रं वर्तते। उपसर्गात् सुनोति इत्यनेनापि अभ्यासात् परस्य सस्य षत्वं भवितुं नार्हति। कुतः? तत्र अभ्यासस्थः यः इण् अभ्यासात् परः यः धात्वयवः सकारः तयोर्मध्ये व्यवधानं वर्तते अभ्यासः। अभ्यासस्य व्यवधानात् कारणात् उपसर्गात् सुनोति इत्यनेनापि षत्वं भवितुं नार्हति। आदेशरूपत्वाभावात् आदेश प्रत्यययोः इत्यनेनापि भवितुं नार्हति। अतः सर्वथा अप्राप्तं यत् षत्वं तद् विधातुम् इदं वाक्यम्। एकं तु प्रयोजनम् इदं। द्वितीयं प्रयोजनं यत्र अभ्यासे इण नास्ति तत्र इणः परत्वाभावात् उत्तरखण्डस्य सकारस्य षत्वम् आदेश प्रत्यययोः इत्यनेन भवितुं नार्हति। अनेन सूत्रेण भवति अभ्यास व्यवधानेपि। उदाहरणं यथा स्था धातोः लिटि किं रूपं भवति? तस्थौ। तत्र अधि इति उपसर्ग योगे अधि तस्थौ। अत्र अभ्यासः वर्तते त शब्दः, तत्र इण नास्ति। अतः तस्मात् परस्य स्था धातोः सकारस्य षत्वम् आदेश प्रत्यययोः इत्यनेन भवितुं नार्हति। उपसर्गात् सुनोति इति सूत्रेणापि भवितुं नार्हति अभ्यासेन व्यवधानात्। अतः तत्र अभ्यासात् परस्य सकारस्य षत्वविधानार्थम् इदं विधिवाक्यम् अस्ति। द्वितीयं प्रयोजनं जातम्। तृतीयम् अपि प्रयोजनम् अस्ति। तत् किम्? यत्र स्तौतिर्ण्योरेव षण्यभ्यासात् इति नियमेन षत्वं वारितं तत्र षत्वस्य प्रतिप्रसवार्थं निषेधं बाधित्वा यः विधिः स भवति प्रतिप्रसवः। उदाहरणेन अवगच्छन्तु। सिच धातोः सिचक्षरणे इत्यस्मात् सनि प्रत्यये सन्नन्तं धातुरूपं भवति सिशिक्ष, लटि रूपं भवति सिशिक्षति। तत्र अभ्यासः यः सि शब्दः तत्र इण वर्तते इकारः, तस्मात् परः यः उत्तरखण्डे सिच वर्तते तस्य आदेशरूपस्य सकारस्य आदेश प्रत्यययोः इति सूत्रेण षत्वं प्राप्तम्। तत् षत्वं निषिध्यते
स्तौतिर्ण्योरेव षण्यभ्यासात् इति नियमेन इदं सूत्रं नियमयति। किं नियमयति? षण् षण् इति रूपं सनः सकारस्य मूर्धन्यादेशः यत्र संजातः तत्र शभूते सनि परतः यदि अभ्यासात् परस्य सकारस्य षत्वं स्यात् तर्हि स्तौतिर्ण्योरेव स्तौतेः स्तु धातोः अणेः ऋन्तस्य धातोः नान्येषां शभूते सनि परे यदि अभ्यासात् परस्य सकारस्य षत्वं भवति तर्हि द्वयोरेव कयोः द्वयोः स्तौतेः अण्यन्तस्य च नान्यस्य इति नियमः अस्ति। अनेन नियमेन शिक्षति इत्यत्र षत्व निषेधः संजातः। अत्र शभूतः सन् वर्तते शिक्ष क्ष इत्यत्र ककारात् परः षकारः अस्ति षत्वं जातम् अस्ति कवर्गात् परस्य सनः सकारस्य आदेश प्रत्यययोः इत्यनेन शभूतः यः सन् वर्तते शिक्ष इत्यत्र तस्मिन् परे अभ्यासः यः सिः तस्मात् परः यः सिच् तस्य अवयवः यः सकारः तस्य षत्वं निषिद्धम् अनेन सूत्रेण अनेन नियमेन यतोहि षणि परे षत्वम् अभ्यासात् परस्य केवलं स्तौतेः भवति अथवा अण्यन्तस्य धातोः भवति। अत्र सिच् धातुः वर्तते न नायं स्तौतिः नापि अण्यन्तः अतः शिक्षति इति रूपं सिद्धं भवति। अत्र अभ्यासः अपि सकारः दन्त्यः अभ्यासात् परः अपि सकारः दन्त्य एव भवति। अत्र यदि अभि इति उपसर्गयोगः क्रियते अभि शिक्षति तदा अत्र अभ्यासात् परस्य सकारस्य षत्वम् अनेन सूत्रेण विधिवाक्येन अस्य सूत्रस्य प्रथमं यद् विधिवाक्यं तेन भवति। उपसर्गस्थात् निमित्तात् परस्य स्थादीनां धातूनां सकारस्य अभ्यासेन व्यवधाने अपि षत्वं भवति। अभि शिक्षति अत्र उपसर्गः अभि तत्स्थं निमित्तम् इण इकारः तस्मात् परः सिच् धातोः सकारः सः अभ्यासेन व्यवहितः तथापि अभ्यासस्य व्यवधानात् उपसर्गात् सुनोति इति सूत्रेण भवितुं नार्हति किन्तु अनेन स्थादिष्वभ्यासेन इति वाक्येन भवति। इदं तृतीयं प्रयोजनं तेन रूपं भवति अभिशिक्षति उत्तरखण्डस्यापि भवति अभ्यासस्य चापि भवति उभयोः षत्वं भवति। अभि इति उपसर्गयोगाभावे उत्तरखण्डस्यापि न भवति स्तौतिर्ण्योरेव इति नियमेन निषेधात् तेन सूत्रेण प्राप्तं निषेधं बाधित्वा स्थादिष्वभ्यासेन इति सूत्रेण पुनः षत्वं प्रतिप्रसूयते तदर्थम् इदं सूत्रं। विधिवाक्यस्य कियन्ति प्रयोजनानि सन्ति त्रीणि। यत्र आदेशरूपः सकारः नास्ति तत्र षत्वार्थम् अयं विधिः यत्र अभ्यासे इण नास्ति तत्र षत्वार्थम् अयं विधिः किञ्च यत्र स्तौतिर्ण्योरेव इति नियमेन निषेधः प्राप्तः अस्ति तत्रापि षत्वार्थम् अयं विधिरस्ति। एवं च विधिवाक्यस्य तीनि प्रयोजनानि सन्ति। उदाहरणेन तानि स्पष्टानि भविष्यन्ति। द्वितीयं वाक्यम् अस्ति नियमवाक्यम्। द्वितीयं वाक्यं किम् अस्ति? स्थादीनाम् अभ्यासस्य च षत्वं भवति। अत्र प्रश्नः अस्ति इदं वाक्यं किमर्थम्? स्थादीनां धातूनाम् अभ्यासस्य सकारस्य षत्वं तु
उपसर्गात् सुनोति इत्यादि भी सूत्रैरेव सिद्धम। उपसर्गस्तात् निमित्तात् अव्यवहितः परः अभ्यासस्थः स्थादीनां धातूनां यः सकारः तस्य सकारस्य षत्वम् उपसर्गात् सुनोति इति सूत्रेण सजिर प्रत्यय इति सूत्रेण स्तन्भे इति सूत्रेण वेष्ट स्वनो भोजने इति सूत्रेण परिनिबिभ्य सेवसित सेव धातु सूत्रेण सिद्धमेव। अतः इदं वाक्यं अनर्थकं व्यर्थम् अस्य किमपि प्रयोजनं नास्ति इति शंका भवितुम् अर्हति। तस्याः शंकायाः उत्तरं किं? सिद्धे सति आरंभो नियमार्थो भवति। अतः इदं वाक्यं नियमार्थम् अस्ति। कः नियमः अस्ति? स्थादीनाम् एव अभ्यासस्य भवति षत्वं न तु सुनोत्यादीनां। स्था धातोः पूर्वे ये धातवः सन्ति सुनोति सुभति स्यति स्तौति स्तोभति एतेषां पञ्चानां धातूनां अभ्यासस्य उपसर्गस्थात् निमित्तात् परस्यापि उपसर्गात् सुनोति इति सूत्रेण प्राप्तम् अपि षत्वम् अनेन नियमवाक्येन निषिध्यते। नियमस्य फलं निषेधे भवति। यदि अयं नियमः न स्यात् तदा सुनोत्यादीनाम् अपि धातूनाम् अभ्यासस्य सस्य षत्वं स्यात्। तन्निषेधार्थम् इदं नियमवाक्यं वर्तते। यथा सुनोतेः स्वादिगण पठितायाः प्रथमो धातुः शून्य अभिषवे तस्य लिटि रूपं भवति सुषाव। सुवतेरपि तदेव रूपं भवति। उदादौ यः शु प्रेरणे इति धातुः वर्तते तस्यापि लिटि रूपं भवति सुषाव। उभयोः धात्वोः एकम् उदाहरणम्। अभि सुषाव इत्यत्र अभि इति उपसर्गस्थात् निमित्तात् परस्य अभ्यासस्थस्य सस्य सुनोतेः सकारस्य अथवा सुवतेः सकारस्य षत्वं प्राप्तम् अस्ति। तत् षत्वम् अनेन नियमवाक्येन स्थादिष्वभ्यासेन च अभ्यासस्य इत्यत्र यद्वितीयं नियमवाक्यं तेन नियमवाक्येन तत् षत्वं निषिध्यते। अतः अभि सुषाव इत्यत्र अभ्यासे सकारस्य षत्वं न भवति। तृतीयः धातुः वर्तते स्यतिः शोऽन्तकर्मणि दैवादिकः यस्य लटि रूपं भवति स्यति लिटि भवति ससौ। आदि च उपदेशे शिति इति ओकारस्य आत्वे सा इति धातोः लिटि रूपं भवति ससौ। तत्र अभि इत्यादि उपसर्ग योगे अभि ससौ। अत्र आदेश प्रत्ययो इति सूत्रस्य प्रवृत्तिर्नास्ति। यतो हि अभ्यासे स इत्यत्र इन् नास्ति। अतः उत्तरखण्डस्य सकारस्य षत्वं न प्राप्तम्। अभि इत्यत्र यः इन् अस्ति इकारः तस्मात् परः यः सकारः अभ्यासे वर्तते तस्यापि षत्वम् आदेश प्रत्यययोः इत्यनेन प्राप्तं निषिध्यते सात् पदाद्योः इत्यनेन। उपसर्गात् सुनोति इति सूत्रेण अभ्यासस्य सकारस्य षत्वं भवितुं नार्हति। यतो हि इदं तस्य इदं बाधकम् अस्ति स्थादिष्वभ्यासेन चाभ्यासस्य। स्थादीनाम् एव अभ्यासस्य षत्वं भवति न तु सुनोत्यादीनां। अनेन नियमवाक्येन अभ्यासस्य षत्वं निषिद्धम्। अभ्यासात् परः यः सकारः तस्य षत्वम् उपसर्गात् सुनोति इति सूत्रेण भवितुं नार्हति अभ्यासेन व्यवधानात्। अनेन सूत्रेण अभ्यासेन व्यवधानेपि यत् सत्वं भवति तदपि स्थादीनाम् एव भवति न तु स्थादेः पूर्वेषाम्। अयं तु स्था धातोः पूर्वः अस्ति स्यतिः।
अतः अत्र न अभ्यासस्य सकारस्य षत्वं भवति नापि उत्तरखण्डस्य सकारस्य षत्वं भवति। अभिससौ इत्यत्र द्वयोरपि सकारयोः षत्वं मूर्धन्यादेशो न भवति। अतः सिद्धं रूपं भवति अभिससौ। शतेः अनन्तरं वर्तते क धातुः स्तौति, स्तु धातुः वर्तते, तस्य लिटि रूपं भवति तुष्टाव तुष्टुवे। उभयपदी अस्ति इत्वात् परस्मैपदे तुष्टाव आत्मनेपदे तुष्टुवे। अत्र तु अभ्यासे सकारः एव नास्ति। उत्तरखण्डे यः सकारः तस्य तु आदेश प्रत्यययोः इत्यनेनैव सिद्धं षत्वम्। यथा उपसर्गं विना तुष्टाव तुष्टुवे तथैव उपसर्गयोगेपि अभितुष्टाव अभितुष्टुवे इति रूपं भवति। अग्रे स्तोभति, स्तुभ धातुः वर्तते, बहुवादिकः आत्मनेपदी, लटि रूपं भवति स्तोभते, लिटि भवति तुष्टुभे। अस्यापि सैव कथा या स्तु धातोः अत्रापि अभ्यासे सकार एव नास्ति। उत्तरखण्डस्य आदेश प्रत्यययोः इत्यनेनैव सिद्धं षत्वम् उपसर्गयोगं विनैव। यथा उपसर्गयोगे तथैव उपसर्गे सत्यपि। अभि तुष्टुभे, नितुष्टुभे, वितुष्टुभे। एवं स्था धातोः प्राक् ये पंच धातवः तेषाम् उदाहरणानि जातानि। इदानीं स्था धातोः आरभ्य दशानां धातूनाम् उदाहरणानि वक्तव्यानि। तेन अस्य सूत्रस्य यत् प्रथमं विधिवाक्यं तस्य प्रयोजनं स्पष्टं भविष्यति। नियमवाक्यस्य तु प्रयोजनानि अवगतानि। सुनोत्यादीनाम् अभ्यासस्य षत्वं न भवति इति। इदानीं यद् विधिवाक्यं तस्य प्रयोजनानि स्थादीनाम् उदाहरणेन अवगतानि भविष्यन्ति। स्था धातोः लिटि रूपं किं भवति? तस्थौ। तत्र अधि अभि इत्यादि उपसर्गयोगे अधि तस्थौ। अत्र अधि इति उपसर्गः, तत्स्थं निमित्तम् एण इकारः, तस्मात् परः अभ्यासः त इति शब्दः तेन व्यवधाने सत्यपि स्था धातोः सकारस्य षत्वं भवति अनेन स्थादिष्वभ्यासेन चाभ्यासस्य इति सूत्रेण प्रथमेन विधिवाक्येन। यदि इदं सूत्रं न स्यात् तर्हि अत्र षत्वं भवेत् न भवेत्। अतो हि अप्राप्ते सति अयं विधिः। कस्मात् न भवेत्? उपसर्गात् सुनोति इति सूत्रेण न भवेत्, यतो हि मध्ये त इति शब्दः व्यवधानं वर्तते। आदेश प्रत्यययोः इत्यनेन न भविष्यति, यतो हि तत्र इणः परत्वं नास्ति। अभ्यासे त शब्दः अस्ति, तत्र इण नास्ति, तस्मात् परः सकारः अस्ति, त इणः परत्वाभावात् तेनापि न भविष्यति। अतः तदर्थं स्था धातोः सकारस्य अभ्यासात् परस्य षत्व विधानार्थम् इदं सूत्रम् आवश्यकम्। अतएव इदं विधिवाक्यम्। तर्हि किं रूपं भवति? अधितष्ठौ अभितष्ठौ नितष्ठौ वितष्ठौ। प्रतस्थौ अत्र न भवति षत्वं, यतो हि प्र इति उपसर्गे इण नास्ति। अग्रे स्था इत्यग्रे किं वर्तते? सेनय। एतद् विषये उक्तमेव। अत्र यः सकारः सः आदेशरूपः नास्ति। अतः अभ्यासात् परस्य सकारस्य अभि सिसे नैषति इत्यत्र अभ्यासात् उत्तरखण्डस्य सकारस्य षत्वम् आदेश प्रत्यययोः इत्यनेन भवितुं नार्हति। न च उपसर्गात् सुनोति इत्यनेन भवितुम् अर्हति। कस्मात् सि इति अभ्यासेन
व्यवधानात् कारणात्। अतः अत्र षत्व विधानार्थम इदं सूत्रम अस्ति। अनेन सूत्रेण अभ्यासात् उत्तरखण्डस्यापि सकारस्य अभ्यासेन व्यवधाने षत्वं भवति, अभ्यासस्य च सकारस्य द्वितीयेन वाक्येन षत्वं भवति। एवं रूपं भवति अभिशेषेणायिषति। सेनि धातोः सन्नन्तस्य इदम् उदाहरणम्। सेन इत्यग्रे किं वर्तते? सेध सी च। अनयोः धात्वोः यानि उदाहरणानि तानि तेषु उदाहरणेषु षत्वम् एतत् सूत्रं विनापि सिद्धम् अस्ति, भवितुम् अर्हति इति उक्तमेव प्राक्। निशिषेध इति यत् उदाहरणं दत्तं तत्र नि इति उपसर्गात् परस्य अभ्यासे सकारस्य षत्वम् उपसर्गात् सुनोति इत्यनेन सिद्धम्। अभ्यासात् परस्य सकारस्य षत्वम् आदेश प्रत्यययोः इत्यनेन सिद्धम्। अतः एतत् सूत्रं विनापि अत्र निशिषेध निशिषि धातुः इत्यादिषु उदाहरणेषु एवमेव सिच धातुः निशिषेच निशिषिचतुः निशिषिचुः इत्यादिषु उदाहरणेषु यद्यपि षत्वं सिद्धमासीत् तथापि अनेनैव सूत्रेण एकेनैव द्वयोरपि अभ्यासस्यापि अभ्यासात् परस्यापि षत्वं विधेयम्। स्थादिषु षत्वात् स्था धातोः उदाहरणं जातं, सेनय धातोः जातं, सिद्ध धातोः जातं, सिच धातोः जातम्। अग्रे वर्तते संज धातुः। संज धातुः वर्तते, तस्य लिटि रूपं भवति ससंज। लटि तु नकार लोपो भवति, दंश संज स्वंजाम शपि इति शपि परे। लिटि तु शप नास्ति, अतः अत्र उपधा नकारस्य लोपो न भवति। तर्हि रूपं भवति ससंज। तत्र अभि इत्यादि उपसर्ग योगे अभिससंज इत्यत्र अभ्यासेन व्यवधाने उत्तरखण्डस्यापि सकारस्य षत्वं किंच अभ्यासस्यापि षत्वं भवति। अभिससंज। अग्रे वर्तते स्वंज धातुः। अयम् आत्मनेपदी वर्तते। अस्य लिटि रूपद्वयं भवति। श्रन्थि ग्रन्थि दम्भि स्वञ्जीनां लिटः कित्वं वा इति व्याकरणान्तरं वचनं वर्तते। तद् वचनं भाष्यकार सम्मतम् अस्ति, भाष्यकारेण सस्वजे इति उदाहरणदानात्। अतः अनेन वचनेन विकल्पेन कित्वं भवति। लिटः कित्वपक्षे नकार लोपो भवति धातोः। अकित्वाभाव पक्षे नकार लोपो न भवति। न लोप पक्षे सस्वजे, न लोपाभाव पक्षे सस्वंजे इति रूपद्वयं भवति। तत्र अभि इत्यादि उपसर्ग योगे अभिसस्वजे अभिसस्वंजे। अत्र स्थादिष्वभ्यासेन चाभ्यासस्य इति सूत्रेण अभ्यासस्य सकारस्य षत्वं तु भवति। उत्तरखण्डस्यापि षत्वं प्राप्तम् अस्ति, किन्तु तत् षत्वं निषिध्यते सदेह परस्य लिटि इति सूत्रम् आगमिष्यति। तत्र सूत्रे वार्तिकम् अस्ति स्वञ्जे रूपसंख्यानम्। यथा शद धातोः अभ्यासात् परस्य सकारस्य लिटि लकारे षत्वं न भवति, तथैव स्वञ्ज धातोः अपि अभ्यासात् परस्य सकारस्य षत्वं लिटि लकारे न भवति। लिटि लकारे एव निषेधः वर्तते इति इदं ध्यातव्यं, न तु अन्यत्र। अन्यत्रापि द्वित्वं भवति, सनि परे यङि परे तत्र निषेधो नास्ति। तर्हि अभ्यास सकार मात्रस्य षत्वं भवति, उत्तरखण्डस्य न भवति। रूपं भवति अभिषस्वजे अभिषस्वञ्जे इति। एवं च उपसर्गात् सुनोति इति सूत्रस्थानां धातूनाम् उदाहरणानि जातानि। अस्य सूत्रस्य अग्रे ये धातवः सन्ति चत्वारः सदिः स्तन्भिः स्वनिः सेवश्च तेषां धातूनां लिटि लकारे उदाहरणानि, अस्य सूत्रस्य उदाहरणानि
अग्रिमे पाठे वक्ष्यन्ते। भवतु अत्रैव स्यात् पाठविश्रान्तिः। ओम शांति शांति शांति।